श्रीशनिनामस्तुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहं मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। इति श्रीभविष्यपुराणे उत्तरपर्वे 14 श्रीशनैश्चरनामस्तुतिः सम्पूर्णम्।